शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्तेर्पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मनशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तकं कमर्चन्त प्राप्नुयुर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तु जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोऽतितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायान् स्तुवन्नाम शंस यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत्। ब्राह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन रसदा। परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यापरायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतां देवतानां च भूतानां यो व्ययः पितः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे। यस्मिन् च प्रलयं यान्ति पुनरेव युगाक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तदा देव भगवान् देवकीसुतः। अमृतांशुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामः हृदयं तस्य शान्त्यर्थे नियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपं दैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः। श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजम् देवकी नन्दन स्रष्टेति शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः
शङ्खभ्रूनन्दकी चक्रीति कीलकम् श्राङ्गदन्वा गदाधर इति हस्त्रम् रताङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामसामगस्सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुषु दर्शनकाल इति दिग्बन्धनः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे विष्णोर्दिव्यसहस्रनाम जपे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेश शुचिमणिविलसत्सैक्यते मौक्तिकानाम् मालाक्लुप्तासनस्तस्फटिकमणिनिवै मौक्तिकै मण्डिताग्रः शुभ्रैरभ्रैरवभ्रैरुपरि विरचितै मुक्तपीयूषवर्षै आनन्देन पुण्यतारिणनलिन तदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिवियदसुरनिलचन्द्रसूर्यश्च नेत्रे कर्णावासा शिरोदै मुखमपि दहुनौ यस्य वास्तेयमभिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यै चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमेशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोभाषिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनामृतं श्याममायताक्षमलङ्कृतम् चन्द्रानानं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। हरिः ओम्। विश्वं विष्णुर्वषत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतमृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्तानुभूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विदाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो महत्प्रभुः विश्वकर्मा मनुस्वस्ता सविस्ता सविरो ध्रुवः अग्रायश्शाश्वतः कृष्णो लोहिताक्षः प्रतार्दनः प्रभूतस्त्रिककुद्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजाभवा अहः संवत्सरो व्याला प्रत्याय सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोग विनिसृतः वसुर्वसुमना सत्यः समात्मा संमितः समः
अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरो बभ्रु विश्वयोनिः शुचिश्रवः अमृतः शाश्वतस्तानुवरारोहो महातपः सर्वगः सर्वविद्बाहुः विश्वक्षेनो जनार्दनः वेदो वेदविदाव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंश चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाधिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशु अमोघः सुचिरूर्जितः अतीन्द्रियः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महात्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधृधृत् महेश्वरो महेभक्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दापतिः मरीचिदमनोहंसः सुपर्णो भुजगोत्तमा हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहा सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनशास्ता विष्णुरात्मा सुरारिः गुरुतमो दामा सत्य सत्य पराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरारनिः अग्रणी ब्राह्मणी श्रीमान् न्यायो नेतो समीरणः सहस्रमूर्ध विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रदमर्दनः अहः संवत्सरो वाणीरनिलो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वश्रुद्विश्वभुक्तिः सत्कर्ता सत्कृता साधु जन्नोर्नारायणो नरः असंख्येयो परमेयात्मा विशिष्टा शिष्टकृत्विचिः सिद्धार्था सिद्धसंकल्पा सिद्धिदा सिद्धिसाधनः वृषही वृषभो विष्णु वृषपर्वा विशोदरः वर्धनो वर्धमानस्य विविक्ता श्रुतिसागरः शुभुजो दुर्धरो वाग्मी महेन्द्रो वासुरो वसुः नैकरूपो बृहद्रूपा सिविविष्टप्ररासनः ओजस्तेजोद्युतिधरा प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करद्युतिः अमृतांशुर्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नात्मा पवनः पावनो नरः कामः कामकृत्कान्ता कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकगायो महाशनः अदृश्यो व्यक्तरूपस्य सहस्रजतनुजज इष्टो विशिष्टशिष्टेष्टशिखण्डिनंशोऽशः क्रोधकृत्कर्ता विश्वबाहुर्महीरथः अच्युत प्रगिर प्राण प्रणदो वासुवानुजा अपामीरदिनशानं नाम प्रतिष्ठितः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोकस्तारणस्तार शूरः शौरिर्जनेश्वरः अनुकूलस्तथा वर्त पद्मी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भ शरीरभृत् महर्तिरुदात्मा महाक्षो गरुडध्वज अतुलः शर्वो भीमा समयोग्नौ अविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरशः महीधरो महाभागो वेगवानमिताशनः उद्भवः शोभनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परमस्पष्ट स्तुष्ट पुष्ट सुरेक्षणः
रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्राणवप्रतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुप्रमाणम् बीजमव्ययम् अर्धोऽनर्धो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्टो भूधर्मयूपा महामुखः नक्षत्रनयने नक्षत्री क्षमः सामसमीहनः यज्ञयुज्यो महीयश्च सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानोत्तमः सुभद्रः सुमुखः सूक्ष्मः सुघोषो सुगदः सुहृत् मनोहरो जितक्रोधो वीरः वीरानः स्वापन्नः स्वागशोऽपि नैकात्मानैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदक्षरम् अक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्सा सिंहो भूता महेश्वरः आदिदेवो महादेवो देवेशो देववृत्तुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारः सत्त्वतां पितः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरणातात्मा महोदधि सयोधः अजो महर्षः स्वभाव्यो जितमित्रो प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मः त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदान्तकृत् महावराह गोविन्द सुषेण कनकाङ्गदिः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गो जितकृष्णो त्रिधा सप्रकर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः शविष्णुसत्तमः सुधन्वागणपरशुधानुग्रहणप्रदः दिविस्फुरशर्वदृयासो वाचस्पतिरयो निजः त्रिसामः सामगः साम निर्वाणम् भेषजम् विशक् सन्न्यासकृतः शान्तो निष्ठा शान्तिपरायणः शुभाङ्गः शान्तिः स्रष्टा कुमुदः कुवलयश्रयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः निवृत्तात्मा संक्षेप्ता क्षेमकृत्स्नः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गश्चानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सकीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षु अनीशश्चाश्वतस्थिरः भूषयो भूषणो भूते विशोकाशोकनाशनः अर्चिस्मानार्चितः कुम्भो विश्रुतात्मा विशोधनः अनिरुद्धो परिहृतः प्रद्युम्नो मितविक्रमः कालनेमि वीरः सौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्ताकृतागमः अनिर्देश्यो पुरुषो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेज महारगः महाकृतर्महायज्ञो महाहविः
स्तव्यप्रियस्तोत्रं सुतस्तोत्रार्णप्रियः पूर्णपुर्ययिता पुण्यकीर्तिरणमर्यः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनः हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासः सुयामुनः भूतवासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो दापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिर्शताननः एकोनैकः सभागाख्यं यत्तत्पदमद्भुतमम् लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्ण हेमाङ्गो वराङ्गश्चन्दनाङ्गदिः वीरः विषमशून्यो कृताशीलचलाचलः अमेऽभिमानदो मान्यो लोकः स्वामी त्रिलोकधृत् सुमेधा मेदनो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वसहस्रावताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकः शृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विवेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गलोकसारङ्ग सुतन्तुस्तान्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरो सुन्दो रत्ननाभः सुलोचनः अर्को वाजश्च निशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरीश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दः पर्जन्यः पावनो निलः अमृतांशो मृतस्वाप्तः सर्वज्ञः सर्वलोकमुखः सुरवः सुव्रतः सिद्धः श्रुतजीश्चतुर्तापनः न्यग्रोधो दुम्बरोश्वस्तः चानुरान्द्रो निचूदनः सहस्रार्चिः सप्तजिह्वा सप्तैः सप्तदाहनः अमूर्तिरणगोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कुशस्थूलो गुणार्निर्गुणो महान् अधृतस्वधृतस्वास्थ्य प्रद्वांशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः अश्रमश्रमणश्याम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्रायप्रियारोहप्रियकृतिवर्धनः रविलोचन सूर्य सविता रविलोचनः अनन्त हुत उद्भोक्ता सुखोदनैकदोद्रजः अनिर्भिन्न सदामर्षि लोकाधिष्ठानमद्भुतः सनातनः कपिलकविरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्षी विक्रम्यूर्जितशासनः शब्दातिगशब्दसहस्रीशर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिनाम्बरः विद्वत्तमो भीतभयो पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यदुष्स्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवासितः अनन्तरूपोऽनन्तश्रीजितमन्युर्भयापः चतुराश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो दाता पुष्करासा प्रजाग्रहः ऊर्ध्वगः सप्तदाचार प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयं प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्युजरादिगः भूर्भुवः स्वः सविता प्रपितामहः
यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत्यग्नि यज्ञभुक् यज्ञसाधनः यज्ञकृत् यज्ञगुह्यम् अन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकी नन्दनः षष्ठे क्षितिसपापनाशनः शङ्खवृन्नन्द्रकी चक्री शार्ङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुधो नमः इति वनमाली दधिशाङ्गी शङ्की चक्री चलन्तकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली दधिशाङ्गी शङ्की चक्री चलन्तकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली दधिशाङ्गी शङ्की चक्री चलन्तकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु श्रीवासुदेवो विरक्षतु ॐ नमः इति भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् यायं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् सोमुत्रेय च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्य शूद्रो शुभमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् भक्तिमान्य सदोत्याय शुचि सत्कृतमानस सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यस्य प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिनाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपा गुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयामुच्येत भीतस्तु मुच्येतापन्नः पदः दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयमार्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवं मदीयाना श्रद्धा भक्ति समन्वितः युज्येतात्मा सुख शान्ति श्रीधृति स्मृतिर्भिः न क्रोधं न मात्सर्यं न लोभो न सुभामतिः भवन्ति कृतपुण्यानां भक्त्यानां पुरुषोत्तमम् नक्षत्राकं दिशो भूर्मयोदितः वासुदेवस्य वीर्येण विवृतानि महात्मनः ससुरासुरगन्धर्वं स यक्षोराक्षसम् जगद्वशे वर्तते कृष्णस्य सचराचरम् इन्द्रियाणि मनो बुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्यायु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमनमाचारं प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषय पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या जिह्वादिकर्म च वेदशास्त्राणि विज्ञान एतत् सर्वं जनार्दनात् एको विष्णुर्महाभूतं पृथग्भूतानेक्षः त्रिलोलोकान्व्याप्यभूतात्मा भूते विश्वभुगाव्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितम् पठ्यते चेत् पुरुषश्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच
यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नम इति व्यास उवाच वासनाद् वासुदेवस्य वासितं ते जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुत ॐ नम इति पार्वती उवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैः नित्यं स्तोतुमिच्छाम्यहम् प्रभो श्रीश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नम इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्ष शिरोर्भवाय सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमो नम इति संजय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूति ध्रुवानितिर्मतिर्मम श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णाः राष्ट्रगीता घोरेषु च वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि सर्वं श्रीकृष्णार्पणमस्तु हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा कृष्णा हरे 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 राम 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 हरे हरे